प्रधानमंत्री नरेंद्र मोदी वाराणसी वासिभ्यः विकासोपहारं प्रदद्यात्। काशीस्थले प्रधानमंत्री 13,000,000,000-तः अपि अधिकमुद्रात्मिकानां विकासपरियोजनानां शुभारम्भं शिलान्यासं च कुर्यात्। इक्षुसमर्थनमूल्ये समेधनपरं मन्त्रिमण्डलस्य निर्णयम् आलक्ष्य कृषकेषु महान् उत्साहः। केन्द्रीयमन्त्रिणौ अनुराग सिंह ठाकुरः अथ अर्जुन मुण्डाः प्रदर्शनकारिणः शान्तिस्थापनार्थम् अध्यर्थितवन्तौ। मन्त्रिद्वयेन कथितं यत् प्रशासनं कृषकाणां समस्यानिराकरणाय वार्तार्थं सदैव अस्ति प्रतिबद्धम्। रायसीना संवादस्य नवमसंस्करणस्य अद्य अन्तिमं दिनं। तावत् विदेशमन्त्री डॉ एस जयशंकरः विशेषसमूहचर्चायां शान्तिसुरक्षाप्रकरणेषु कुर्यात् चर्चाम्। अर्थव्यवस्थामालक्ष्य सुखदा सूचना। वैश्विकनिवेशपरामर्शकसमवायेन जेफ्रीज इत्येतेन अग्रिमं वर्षत्रयं यावत् भारतस्य तृतीयार्थव्यवस्थात्वेन भवितुं प्रकटितम् अनुमानम्। क्रीडावार्तासु भारत-इंग्लैंड-दलयोः मध्ये रांचीनगर्याम् आरभेत अद्य प्रभृति पञ्चनिकषस्पर्धा शृङ्खलायाः चतुर्थी निकषस्पर्धा। शृङ्खलायां हि तावत् एकस्पर्धां विरुध्य स्पर्धाद्वयं विजित्य अग्रेसरत्वं भजमानं भारतीयं दलं निकषशृङ्खलां जेतुं तत्परम्। अथ ऋतुविभागेन रविवासरं यावत् पूर्व तदुत्तरवर्तिषु बहुषु भारतीयक्षेत्रेषु वृष्टेः संभावना व्यक्ता अस्ति। आगामि दिवसेषु दिवसीय तापमानाङ्कने अपि प्रवर्धनं संभाव्यते। अभिवादे अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी गतदिने वाराणसी नगरं सम्प्राप्तः। तत्र सम्प्राप्तस्य प्रधानमन्त्रिणः लाल बहादुर शास्त्री विमानपत्तनस्थले मुख्यमंत्री योगी आदित्यनाथः, केन्द्रीयमन्त्री महेन्द्रनाथ पाण्डेयः, भाजपादलस्य प्रदेशाध्यक्षः भूपेन्द्र चौधरी अथ पर्यटनमन्त्री जयवीर सिंहः तदीयं भव्यं स्वागतं समाचरितवन्तः। प्रधानमंत्री वाराणसी नगरे अस्ति। तत्र सः 13,000,000,000-तः अधिकरूप्यकमितानाम् अनेकासां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। एतासु परियोजनासु वाराणसी नगरे मार्गोद्योग, पर्यटन, वस्त्र, स्वास्थ्य क्षेत्राणि अधिकाधिकं लाभान्वितानि भविष्यन्ति। वाराणसी यात्रावधौ काशी हिंदू विश्वविद्यालयस्य स्वतन्त्रता भवने आयोजयिष्यमाणे एकस्मिन् कार्यक्रमे सांसद प्रश्न मंच प्रतियोगिता, सांसद संस्कृत प्रतियोगिता, सांसद छायांकन प्रतियोगिता इत्येतासु विजेतृत्वम् अवाप्तेभ्यः प्रतिभावद्भ्यः छात्रेभ्यः प्रधानमंत्री मोदी पुरस्कारान् अपि प्रदद्यात्। वाराणसी यात्रावधौ तावदसौ काशी हिंदू विश्वविद्यालयं निकषा स्थिते सीर गोवर्धनपुरस्थले गुरु रविदासस्य जन्मस्थल्याम् अभिनवतया स्थापितायाः रविदास प्रतिमायाः अनावरणमपि कुर्यात्। अत्रान्तरे प्रधानमंत्री रविदास जन्मस्थलीं निकषा प्रायः 32 कोटिरूप्यकमितानां विभिन्नानां विकासकार्याणाम् अपि उद्घाटनं कुर्यात्। सहैव प्रधानमंत्री 62 कोटिमूल्यव्ययेन निर्मास्यमानस्य रविदास संग्रहालयस्य अथ तदन्तर्वर्तिनः उद्यानस्य च सौन्दर्यीकरणार्थम् आधारशिलां स्थापयेत्। प्रधानमंत्री नरेंद्र मोदी अहमदाबाद नगरे गुजरात सहकारी दुग्ध विपणन महासंघस्य स्वर्ण जयंती समारोहे ह्यः भागं गृहीतवान्। एष भव्यः समारोहः मोटेरा इत्यत्र नरेंद्र मोदी क्रीडाङ्गणे आयोजितः अभवत्। एतस्मिन् अवसरे प्रधानमंत्री एकां प्रदर्शनीम् अपि अवलोकितवान्। गुजरात सहकारी दुग्ध विपणन महासंघस्य स्वर्ण जयंती समारोहे एतस्मिन् 1,2,00,000-अधिकाः कृषकाः एकत्रिताः जाताः। ते सर्वे प्रधानमन्त्रिणः सहृदयं स्वागतं कृतवन्तः। प्रधानमन्त्री अपि तेषां समेषां हस्तोत्थापनपुरस्सरम् अभिवादनं विहितवान्। समारोहस्थले मञ्चे प्रधानमन्त्रिणः पारम्परिकरीत्या स्वागतं जातम्। एतस्मिन् अवसरे उत्कृष्टाः सांस्कृतिककार्यक्रमाः अपि प्रस्तुताः जाताः। प्रधानमन्त्रिणा कलाकाराणां प्रस्तुतिः प्रशंसिता, तेषां प्रोत्साहनमपि तेन कृतम्।
समारोहक्रमे प्रधानमन्त्रिणा अमूल डेयरी इत्यादीनां दुग्धसंयन्त्राणाम् अवलेह दुग्धोत्पादादीनां संयन्त्रविस्ताराणां च उद्घाटनं कृतम्। वस्तुतः तेन अनेकेषामेव दुग्धोत्पादसंयन्त्राणाम् उद्घाटनं कृतम् इति अवधेयास्पदम्। अत्रैव स्वर्णजयन्ती समारोहं सम्बोधयन् प्रधानमन्त्रिणा भारतस्य दुग्ध तदुत्पाद विनिर्माण क्षेत्रे विकासस्य प्रशंसा कृता। सहकारेण एतस्मिन् क्षेत्रे अवाप्यमाना सफलता नूनं विलक्षणा इत्यपि तेन वर्णितम्। प्रधानमन्त्रिणा उक्तं यत् विगत 10 वर्षेषु देशे दुग्ध तदुत्पाद विनिर्माण क्षेत्रे उत्कृष्टा प्रगतिः जाता इति। अगर मैं पिछले 10 साल की बात करूं तो भारत में दूध उत्पादन में करीब 60% वृद्धि हुई है। पिछले 10 वर्षों में प्रति व्यक्ति दूध उपलब्धता भी करीब 40% बढ़ी है। दुनिया में डेयरी सेक्टर सिर्फ 2% की दर से आगे बढ़ रहा है, जबकि भारत में डेयरी सेक्टर 6% की दर से आगे बढ़ रहा है। प्रतिशतं 77मितम् अनुमोदनमानाङ्कनम् अवाप्य प्रधानमन्त्री नरेन्द्र मोदी पुनः विश्वस्य सर्वतः लोकप्रियः नेता इति उद्भूतः इति मॉर्निंग कंसल्ट इत्यस्य सर्वेक्षणेन ज्ञातमस्ति। प्रधानमन्त्री नरेन्द्र मोदी संयुक्तराज्यामेरिकीयं राष्ट्रपतिं जो बाइडेन इत्येतम् अथ ब्रिटेन देशस्य प्रधानमन्त्रिणं ऋषि सुनकं च पृष्ठीकृतवान्। सर्वेक्षणानुसारेण प्रधानमन्त्रिणः नरेन्द्र मोदिनः अनुमोदनमानाङ्कनं मेक्सिको देशस्य राष्ट्रपतेः आंद्रेस मैनुएल लोपेज ओब्राडोर इत्यस्मात् प्रतिशतं 13 अधिकमस्ति, यः सूच्यां द्वितीयस्थानम् अवाप्तवान्। वस्तुतः प्रधानमन्त्री नरेन्द्र मोदी विगतेषु वर्षेषु निरन्तरम् एतस्यां सूच्यां शीर्षस्थाने एव राजमानः अस्ति। कृषकान्दोलन विषये ह्यः केन्द्रीय कृषिमन्त्री अर्जुन मुण्डाः रांचीनगरे संवाददातृभिः सह संवादक्रमे उदघोषयत् यत् पञ्जाबराज्ये कृषकसङ्घटनैः सह अनेकस्तरीयाः सार्थकवार्ताः जाताः इति। कृषकाणां हिताय कार्यं कर्तुं प्रशासनं पूर्णतः प्रतिबद्धमेव इति कृषिमन्त्री प्रतिपादितवान्। पंजाब में किसान संगठनों के साथ किसानों के मसले पर कई दौर की बातचीत हुई है और अभी भी हम बातचीत के लिए किसान संगठनों से कहा है कि इसका समाधान बातचीत के माध्यम से हम निकालेंगे, क्योंकि किसी भी समस्या का समाधान बातचीत के माध्यम से ही निकलता है, वार्ता के माध्यम से ही निकलता है। और ये देश हम सबका है, हम सबको मिलकर के देश का समाधान निकालना चाहिए ऐसे समय में कि हर आदमी के लिए वो लाभदायी हो सके। राष्ट्रीय अनुसूचित जनजात्यायोगः ह्यः संदेशखाली क्षेत्रस्य स्थितिं निरीक्षितुं तत्र प्राप्तवान्। राष्ट्रीय मानवाधिकारयोगः पश्चिमबङ्गालस्य संदेशखाली इति स्थले प्रवर्तमानां हिंसामालक्ष्य घटनायाः अन्वीक्षणाय स्वीयं दलमेकं तत्र घटनास्थलं प्रति प्रेषितवान् इत्यपि विशेषः। एतत् सन्दर्भे राष्ट्रीय मानवाधिकारायोगेन राज्यस्य मुख्यसचिवः 4 सप्ताहाभ्यन्तरे एव प्रतिवेदनं प्रस्तोतुम् आदिष्टः अस्ति। केन्द्रीय संस्कृति विदेश राज्य मंत्री पदासीना मीनाक्षी लेखी नवदिल्ल्यां लोधी रोड स्थिते वीर सावरकर उद्याने नवदिल्ली नगरपालिका परिषद द्वारा नवीनीकृतं सार्वजनिकं पुस्तकालयम् उद्घाटितवती। पुस्तकालयस्य उद्घाटनानन्तरं मीनाक्षी लेखी उक्तवती यत् पुस्तकालयं तादृशं स्थानं भवति यत्र अधीत्य कश्चन अपि जनः अधिगमानन्दम् अनुभवितुं शक्नोति इति। कांग्रेस दलीयः नेता राहुल गांधी पुनरपि स्वकीयं विवादाधृतं वक्तव्यमाधृत्य चर्चा विषयः जातः अस्ति। वस्तुतः तेन काशीस्थ युवजनानां विषये टिप्पणी कृता आसीत् यत् वाराणस्याः आरात्रिवाद्यादिभिः संयुताः मद्यपानेन प्रमत्ताः इव सर्वथा आलक्ष्यन्ते इति। राहुल गांधी एतत् सर्वं रायबरेली जनपदे स्वकीयायां भारत जोड़ो न्याययात्रा इत्याख्यायां भारत योजन न्याययात्रायाम् उक्तवान्।
अथ इतः प्रभृति एव तदीया एषा टिप्पणी सर्वतः निन्द्यते। भारतीय जनता पार्टी इत्येतत् पक्षतः केन्द्रीयमन्त्रिपदासीना स्मृतिः ईरानी इत्यसौ आक्षिप्तवती यत् एतेन राहुलगान्धी वक्तव्येन ज्ञायते यत् तदीयहृदि उत्तरप्रदेशार्थं कियद् विषं प्रभृतमस्ति इति। भाजपा इत्येतत् दलीयः वरिष्ठः नेता रविशङ्करप्रसादः न्यरूपयत् यत् पीडाजनकम् एतद् वक्तव्यं नूनम् इति। न जाने राहुलः कदा सर्वतः भद्रकथनप्रयोगे दक्षः भवेत्। एतेन तु असौ जनता जनार्दनस्यैव अपमानं कुर्वन् अस्ति असौ इति। दिल्ली मद्य नीतिगत भ्रष्टाचार प्रकरणे आरोपी मनीष सिसोदिया इत्यसौ राउज एवेन्यू न्यायालये प्रस्तुतः जातः। न्यायालयेन मनीष सिसोदिया इत्यस्य न्यायिकं निग्रहणं मार्च मासस्य 12 दिनाङ्कं यावत् प्रवर्धितम् अस्ति। केन्द्रीयान्वीक्षणाभिकरणेन न्यायालये अन्वेषणस्य स्थितिपरं प्रत्यग्रं प्रतिवेदनं तावत् प्रस्तुतं। न्यायालयेन उक्तं यत् इदानीं प्रतिवेदनं हि तत् न संविभाजयिष्यते इति। रायसीना संवादस्य नवम संस्करणस्य अद्य अन्तिमं दिनमस्ति। अत्रान्तरे विदेशमन्त्री डॉक्टर एस जयशङ्करः विशेषसमूहचर्चायां शान्तिसुरक्षाप्रकरणेषु कुर्यात् चर्चाम्। वैश्विक निवेश परामर्शक समवायेन जेफरीज इत्येतेन भारतीयार्थव्यवस्थायै निवेशाय च स्वीकारात्मकम् अनुमानम् अभिव्यक्तमस्ति। वैश्विक निवेश परामर्शक समवायस्य अनुसारम् अग्रिमं वर्षत्रयं यावत् भारतस्य अर्थव्यवस्था विश्वे तृतीया बृहत्तमा अर्थव्यवस्था भविष्यति इति विशेषः। भारत इंग्लैंड दलयोः मध्ये रांचीनगरे अद्य प्रभृति पञ्चनिकषशृङ्खलायाः चतुर्थी निकषस्पर्धा आरभेत। शृङ्खलायां हि तावत् इंग्लैंड दलीयम् एकस्पर्धाविजयं विरुध्य स्पर्धाद्वयं विजित्य भारतम् अग्रेसरत्वमस्ति भजमानम्। अथ पञ्चनिकषसंयुतां शृङ्खलां जेतुमपि भारतीयं दलं तत्परं भवेत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।